नमस्कार नमस्कार। धन्यवाद। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अस्तु भवन्तः उपविशन्तु। इदानीं वयं सुभाषितम् उच्चारयामः। अधमाधनमिच्छन्ति धनं मानं च मध्यमाः उत्तमामानमिच्छन्ति मानो हि महतां धनम्। पुनश्च उच्चारयामः। अधमाधनमिच्छन्ति धनं मानं च मध्यमाः उत्तमाधनमिच्छन्ति मानो हि महतां धनम्। अस्यार्थः अस्ति अधमाधनमिच्छन्ति। यः नीच व्यक्तित्व अस्ति, यः अधम व्यक्ति अस्ति, ते केवलं धनमेव इच्छन्ति, मानम् इत्यादिकं न इच्छन्ति, केवलं धनम् इच्छन्ति। धनं मानं च मध्यमा मध्यमा व्यक्ति किम् इच्छन्ति? धनमपि इच्छन्ति, मानमपि इच्छन्ति। मानम् इति सम्मानम्। यतमः धनं मानं च मध्यमा मध्यम व्यक्तित्व यत् अस्ति, ये सन्ति ते किम् इच्छन्ति? धनमपि इच्छन्ति, स्वस्य सम्मानमपि इच्छन्ति, स्वस्य गरिमापि इच्छन्ति, उत्तममानम् इच्छन्ति। परन्तु उत्तम ये व्यक्तित्व सन्ति, ये जनाः सन्ति, ते मानम् इच्छन्ति, धन अपेक्षया मानम् इच्छन्ति। तर्हि उत्तम जनाः धन अपेक्षया मानम् इच्छन्ति। मानो हि महतां धनम् मानं हि उत्तम जनानां कृते मानम् इति सम्मानम्। मानं किमस्ति? सम्मानं। मानं किमस्ति? सम्मानं। स्वस्य सम्मानं, स्वस्य गरिमा, यत् गरिमा इच्छन्ति। अतः उत्तमजनानां कृते मान इति सम्मान एव महद्धनम् अस्ति। ज्ञातवन्तः?